हनुमान्विवृत्तनयनः चण्डः स मरदुर्जयः दनुःशक्रदनुःप्रत्यं महद्रुचिरसायकं विस्फोरयनो वेगेन वज्राशनिशमस्वनं तस्य विस्फारघोषेण दनुषो महतादिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रथेन करयुक्तेन तमागतमुदीक्ष्य सः हनुमान्वेगसम्पन्नो जहर्ष चननाद च तं तोरणविटङ्कस्तं हनुमन्तं महाकपिं जम्बुमालीमहाबाहुः विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैः दशभिस्तं कपीश्वरं तस्य तत् शुशुभेत्रामं शरणेनाभिहतं मुखं शरदिवाम्बुजं फुल्लं विदं भास्कररश्मिना ततस्य रक्तं रक्तेन रजितं सुसुभेमुखं। मुखं यथाकाशे सिक्तं चुकोपबाना चुकोपबानाविहतो राक्षस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां तरसातां समुत्पाट्य चिक्षेप बलवद्वली तां शरैर्धसभिः क्रुद्धा साधयामास राक्षसः विपन्नं कर्म तद्दृष्टा हनुमांश्च सालं शालं विपुलमुत्पाट्य भ्रामयामासवीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेप सुबहून् बाणान् जम्बुमालीमहाबलः सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तुस्तनान्तरे ससरैः पुरितनुः क्रोधेन महतावृतः तमेव परिघं गृह्य भ्रामयामास वे गतः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिघं पातयामास जम्बूमालेर्महोरसि तस्य चैव शिरो नास्ति न ना बाहु न च जानुनी न ना धनुर्नरधो नास्वस्तत्रा दृश्यन्तनेशवः सहतस्तरसातेन जम्बुमालीमहाबलः पपातनिहतो भूमौ चूर्णिताङ्गविभूषणः जम्बुमालिं च निहतं किङ्कराणांश्च महाबलान् चुक्रोध रावणश्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रा नतिवीर्यविक्रमान् समादिदेशासु निशाचरेश्वरः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे चतुश्चत्वारिंशत्